नमस्कारः शुभसन्ध्या OSSTET विंशति एकविंशतिवर्षस्य संस्कृतकक्षां प्रति सर्वेषां स्वागतम्। अद्य वयं संस्कृतस्य प्रथमभागं शिक्षादानपद्धति अर्थात् एजुकेशनल सिस्टम् इति भागस्य प्रथम अन्वितिः संस्कृतशिक्षणं विषये आलोचनां कुर्मः। तत्र संस्कृतशिक्षणस्य महत्त्वं तथा च उद्देश्यम् इति प्रथमः अंशः अस्ति। तस्मिन् विषये अद्य वयं चर्चां कुर्मः। शिक्षणस्य त्रयः मुख्यः उद्देश्याः सन्ति। तत्र ज्ञानात्मकपक्षः, भावात्मकपक्षः, पुनश्च मनोगत्यात्मकपक्षः। एते त्रयः शिक्षणस्य मुख्याः उद्देश्याः सन्ति। अस्मिन् विषये अद्य वयं चर्चां कुर्मः। पुनश्च संस्कृतशिक्षणस्य महत्त्वं तस्मिन् विषये अपि चर्चां कुर्मः। ततः पूर्वम् अहम् एकां सूचनाम् अत्र दातुम् इच्छामि। ऐसमः संस्कृतभारती उत्कलपक्षतः रथयात्रायाः साक्षात् प्रसारणं यूट्यूब् द्वारा अभवत्। अतः भवन्तः तदपि यूट्यूब् तः द्रष्टुम् अर्हन्ति। OSSTET मध्ये यूनिट 1 मध्ये किमस्ति, संस्कृतशिक्षणम् इति प्रथमः अंशः अस्ति। तत्र संस्कृतशिक्षणस्य महत्त्वम् उद्देश्यं च इति विषयः प्रारम्भिकसमये एव अस्ति। अर्थात् संस्कृतशिक्षणस्य सामान्यं महत्त्वं किम् अस्ति, पुनश्च शिक्षणस्य उद्देश्यं किम् अस्ति, विषयद्वयं प्रारम्भिकसमये एव अस्ति। अतः अद्य वयं संस्कृतशिक्षणस्य सामान्यं महत्त्वं तथा च उद्देश्यं किम् अस्मिन् विषये एव आलोचनां कुर्मः। अनन्तरम् अग्रिमेषु दिनेषु वयं माध्यमिकस्तरे संस्कृतशिक्षायाः महत्त्वं, संस्कृतशिक्षायाः सुगमकौशलं, श्रवणवाचनपठनलेखनम् इत्यादिषु विषयेषु आलोचनां कुर्मः। किन्तु अद्य केवलं वयं सामान्यरूपेण संस्कृतशिक्षणस्य सामान्यं महत्त्वम् उद्देश्यं च किम् अस्ति अस्मिन् विषये एव आलोचनां कुर्मः। एतस्मात् अंशात् परीक्षायां 10 अङ्काः एव आगच्छन्ति। किन्तु तत्र मुख्यरूपेण संस्कृतशिक्षणस्य महत्त्वं पुनश्च उद्देश्यम् एतस्मात् भागात् एव अधिकाधिक अङ्कान् एव आगच्छन्ति। प्रारम्भिकसमये संस्कृतभाषायाः महत्त्वं किम् अस्ति, विद्यालयस्तरे संस्कृतपाठनस्य किं महत्त्वं, तस्मिन् विषये किञ्चित् आलोचनां कुर्मः। यतोहि भवन्तः सर्वे संस्कृतछात्राः पुनश्च संस्कृत अनुरागिणः। अतः चिन्तयामि भवन्तः सर्वे संस्कृतभाषायाः महत्त्वविषये सामान्यरूपेण जानन्ति। तथापि अहं सामान्यरूपेण एकं द्वयं बिन्दुः उपरि एव आलोचनां कृत्वा एव अग्रे गच्छामि। विद्यालयस्तरे संस्कृतं पाठनस्य किं महत्त्वमस्ति, संस्कृतभाषा सर्वासां भारतीयभाषाणां जननी अस्ति। एतदेकं महत्त्वमस्ति। द्वितीयमस्ति, संस्कृतभाषया एव अस्माकं 4 वेदाः, 18 पुराणानि, धर्मशास्त्राणि इत्यादि अपि रामायणं महाभारतग्रन्थाः एते सर्वे संस्कृतभाषया एव सन्ति। संस्कृतस्य भाषासाहित्यव्याकरण आदिषु समृद्धं वर्तते। जानीमः वयं सर्वे संस्कृतस्य यत् साहित्यं वर्तते, यत् व्याकरणम् अस्ति, तत् सर्वम् इदानीम् अपि वैज्ञानिकी अस्ति। संस्कृतव्याकरणम् इदानीमपि वैज्ञानिकी अस्ति। पुनश्च संस्कृतस्य साहित्यम् इदानीम् अपि सुसमृद्धम् अस्ति। अतः अपि विद्यालयस्तरे अपि संस्कृतभाषापाठनस्य महत्त्वम् इदानीन्तनसमाजे अपि अस्ति। संस्कृतभाषायां बौद्धिक आध्यात्मिकज्ञानादि निहितम् अस्ति। संस्कृतभाषायां बौद्धिकम् अर्थात् संस्कृतस्य सुभाषितानि, हितोपदेशकथाः एतानि सर्वाणि अपि संस्कृतभाषया एव सन्ति। पुनश्च आध्यात्मिकविषयाः, रामायणं महाभारतम् एते ग्रन्थाः, योग आयुर्वेद इत्यादि शास्त्राणि अपि संस्कृतभाषया एव निहितानि सन्ति। पुनश्च अन्ते वदति संस्कृत एव भारतीयसंस्कृतिः निहितम् अस्ति। संस्कृतभाषायाम् एव अस्माकं या भारतीयसंस्कृतिः, सनातनसंस्कृतिः संस्कृतभाषया एव अस्ति। अतः विद्यालयस्तरे संस्कृतभाषाम् अस्माकं पाठनीयं। चिन्तयामि भवन्तः सर्वे अपि संस्कृतभाषायाः महत्त्वविषये सामान्यरूपेण जानन्ति।
अतः अहम् अधिकं न उक्त्वा इदानीम् उद्देश्यं प्रति गच्छामि। शिक्षणस्य किम् उद्देश्यम् अस्ति, पुनश्च संस्कृतशिक्षणस्य किम् उद्देश्यम्, उभयोः विषये वयम् अस्माकं इदानीं वयं चर्चां कुर्मः। उद्देश्यं, कस्य उद्देश्यं? संस्कृतशिक्षणस्य उद्देश्यं। संस्कृतशिक्षणं नाम भाषाशिक्षणं भवतु अथवा विषयशिक्षणं भवतु, सर्वेषाम् उद्देश्यं किमपि एव भवति एव। प्रारम्भिकसमये पश्यामः उद्देश्यम् एषः शब्दः कथं भवति, उद्देश्यम् एषः शब्दः कथं निष्पन्नः भवति। उत् उपसर्गपूर्वकं दिस् धातुः कर्मणि इण्यत् प्रत्यययोगे उद्देश्यं शब्दः सिद्धं भवति। अर्थात् उत् उपसर्गः अस्ति, उत् उपसर्गात् परं दिस् धातुः अस्ति, तस्य नाम वर्तते दिस् धातु, तत्र कर्मणि इण्यत् प्रत्यये उद्देश्यं शब्दस्य निष्पन्नः भवति, यस्य अर्थो भवति दिशानिर्देशकरणम् इति। उद्देश्यस्य अर्थं किम् अस्ति? दिशानिर्देशकरणम् इति। सर्वे एतत् पश्यन्तु, एतत् वाक्यम् अग्रे एतस्य वाक्यस्य व्यवहारं भविष्यति। दिशानिर्देशकरणम् इति उद्देश्यं दिशां दर्शयति, दिशां दर्शयति, लक्ष्यं प्रति प्रेरयति च। अर्थात् दिशां दर्शयति, सम्यक् मार्गं दर्शयति। किमपि कार्यस्य उद्देश्यं किमपि भवति, स किं करोति? एकं दिगं दर्शयति, दिशां दर्शयति, पुनश्च लक्ष्यं प्रति, स्वलक्ष्यं प्रति प्रेरयति। कश्चन बालः यदि द्विचक्रिकाचालनं चालयितुम् इच्छति, तस्य उद्देश्यमस्ति द्विचक्रिकाचालनं, तदर्थं सः किं करोति? उद्देश्यमस्ति द्विचक्रिकाचालनं, तदर्थं सः किं करोति? प्रयत्नं करोति। तस्य लक्ष्यमस्ति द्विचक्रिकया अन्यत्र गमनम्। एतत् अस्ति उद्देश्यविषये भवन्तः ज्ञातवन्तः। इदानीं शिक्षणस्य किम् उद्देश्यमस्ति, उद्देश्यस्य सामान्यपरिभाषा ज्ञातवन्तः, उद्देश्यशब्दस्य अर्थं किं ज्ञातवन्तः। इदानीं पश्यामः शिक्षणस्य उद्देश्यविषये। शिक्षण उद्देश्यस्य अन्तर्गतः त्रयः मुख्यः बिन्दवः सन्ति। अर्थात् शिक्षणसम्बन्धे त्रयः मुख्यः बिन्दवः सन्ति। एकमस्ति दिशा, व्यवस्थितपरिवर्तनं, क्रिया। अर्थात् किमपि वयं कार्यं कुर्मः तत्र मुख्यमस्ति एकं दिगं वयं पश्यामः, लक्ष्यं स्थापयामः, तद्भवति दिशा, व्यवस्थितपरिवर्तनम्, आवश्यकतानुसारं तत्र वयं परिवर्तनं कुर्मः, अनन्तरं वयं तत्र क्रियामपि कुर्मः, अनुक्रियां, मूल्याङ्कनम् इत्यादि वयं तत्र कुर्मः। अस्तु, उद्देश्यानां निर्धारणे विवेकमाध्यमेन करणीयं। वयं किं कुर्मः? यदा उद्देश्यानां वयं निर्धारणं कुर्मः तदा विवेकमाध्यमेन, अर्थात् बहुचिन्तनं कृत्वा एव कुर्मः। यदा वयम् उद्देश्यं साफल्यनिमित्तं गच्छामः तदा बहुचिन्तनं मननं कृत्वा एव कुर्मः। संस्कृतशिक्षणस्य उद्देश्यानां निर्धारणसमये त्रयः ध्येयाः पक्षाः सन्ति। तथैव संस्कृतशिक्षणस्य उद्देश्यानां यदा वयं निर्धारणं कर्तुं गच्छामः तदा वयं अत्रापि त्रयः मुख्यः ध्येयाः पक्षाः सन्ति। संस्कृतस्य उद्देश्यं सिद्धिनिमित्तं यदा वयं प्रयत्नं कुर्मः तदा वयं किं कुर्मः? त्रयः मुख्यः ध्येयपक्षाः सन्ति, त्रयः मार्गाः सन्ति। पक्ष अर्थात् मार्गः, उपायः इत्यपि वक्तुं शक्नुमः। केचते प्रारम्भिकसमये अस्ति ज्ञानात्मकपक्षः, एतद्भवति ज्ञानात्मकपक्षः, यतः वयं ज्ञानं ग्रहणं कुर्मः। भावात्मकपक्षः, अस्माकं भावनासु चिन्ताधारासु यत्र परिवर्तनं भवति तद्भवति भावात्मकपक्षः। अनन्तरम् आगच्छति मनोगत्यात्मकपक्षः, अर्थात् यत्र अस्माकं मनसु एव परिवर्तनं सामान्यरूपेण आगच्छति तदस्ति मनोगत्यात्मकपक्षः इति। यदि भवन्तः एतस्य विषयस्य PDF प्राप्तुम् इच्छन्ति हिन्दीभाषया, ओडियाभाषया अथवा आङ्ग्लभाषया, तर्हि भवन्तः टेलिग्राम् चेनल् मध्ये प्रवेशं कर्तुम् अर्हन्ति। ततः भवन्तः एतस्य PDF अपि प्राप्तुम् अर्हन्ति। अस्तु, इदानीं वयं पश्यामः ज्ञानात्मकपक्षविषये किम् अस्ति। प्रारम्भिकसमये किम् अस्ति? ज्ञानात्मकपक्षः। परीक्षासु अपि बहुवारम् आगच्छति। शिक्षण उद्देश्यानां विषये वा शिक्षणस्य उद्देश्यान् प्राप्तुं कति पक्षाः सन्ति इति। पुनश्च एवमपि कदाचित् आगच्छति उद्देश्यानां निर्धारणसमये कति पक्षाः सन्ति, एवमपि प्रश्नः आगच्छन्ति। अत्र प्रारम्भिकसमये अस्ति ज्ञानात्मकपक्षः। ज्ञानात्मकपक्षविषये अत्र किं लिखितमस्ति? ब्लूम् महोदयः एकः
पाश्चात्यवैज्ञानिकः आसीत् ब्लूम्, तस्य पूर्णनाम वर्तते बेञ्जमिन् ब्लूम्। अत्र केवलं ब्लूम् इति अहं लिखितवान्, किन्तु एतस्य पूर्णनाम अस्ति बेञ्जमिन् ब्लूम्। बेञ्जमिन् ब्लूम् महोदय 1956 ख्रीष्टाब्दे, केचन अपि वदन्ति 1954, किन्तु प्रायतः वैज्ञानिकाः वदन्ति 1956 तमे वर्षे एकं पुस्तकं रचितवान्। तत्र सः उल्लेखं कृतवान् ज्ञानात्मकपक्षस्य निर्धारणाय, ज्ञानात्मकपक्षस्य विकासाय षड्वर्गाः सन्ति। ज्ञानात्मकपक्षस्य विकासाय कति वर्गाः सन्ति? षड्वर्गाः सन्ति इति सः बेञ्जमिन् ब्लूम् महोदयः स्वस्य पुस्तके लिखितवान्। के च ते षड्पक्षः? प्रारम्भिकसमये अस्ति ज्ञानं, द्वितीय अस्ति बोधः, तृतीय अस्ति प्रयोगः, विश्लेषणः, संश्लेषणं, मूल्याङ्कनम्। एते षड्पक्षाः सन्ति, ये ज्ञानात्मकपक्षस्य अंशाः सन्ति। अत्र भवन्तः द्रष्टुम् अर्हन्ति, एषः सोपानम् अस्ति। ज्ञानात् परं बोधः आगच्छति, बोधात् परं प्रयोगः आगच्छति। एतेषां भिन्नता कदापि न भवति। एतदपि बहु उपयोगी प्रश्नः अस्ति, बहुवारं परीक्षासु अपि आगच्छति। ब्लूम् महोदयः ज्ञानात्मकस्य कति पक्षाः सन्ति इति उक्तवान्, एषः अपि एकः प्रश्नः अस्ति। पुनश्च निम्नोक्तलिखितेषु कः ज्ञानात्मकपक्षस्य अन्तर्भुक्तः नास्ति, एवमपि प्रश्नाः भवितुम् अर्हन्ति। अतः सोपानानुसारं ज्ञानात्मकपक्षस्य षड् अंशान् भवन्तः सर्वे स्मरणे स्थापयन्तु। इदानीं पश्यन्तु, प्रत्येकस्य अंशं वयं जानीमः, तस्य अर्थं जानीमः। ज्ञानात्मकपक्षस्य षड्पक्षाः सन्ति। षड्पक्षाणां किं महत्त्वम् अस्ति, कस्य किं कार्यं, किमर्थं सोपानानुगुणं गच्छति, एतेषु विषयेषु अपि वयम् इदानीं चर्चां कुर्मः। प्रारम्भे अस्ति ज्ञानं। न्यूनतरतः उच्चतरं प्रति गच्छति, अर्थात् ज्ञानं न्यूनस्तरे अस्ति, न्यूनस्तरतः उच्चस्तरं प्रति गच्छति। अर्थात् इतः ज्ञानतः कस्यचित् जनः मूल्याङ्कनं प्रति गच्छति। ज्ञानतः सः ग्रहणं करोति, मूल्याङ्कने सः तस्य परिशीलनं करोति। ज्ञानम् अर्थात् किम्? उदाहरणं वयं पश्यामः। कदाचित् वयं लघुबालकानां कृते, संस्कृतछात्राणां कृते अपि सम्भाषणं वयं पाठयामः। तदा वयं वदामः मम नाम, मम नाम, एवं वयं पाठयामः मम नाम, मम नाम। एतत् किं करोति सः? प्रारम्भिकसमये श्रुत्वा, केवलं शृत्वा एव ज्ञानग्रहणं करोति। मम नाम इति तस्य कृते ज्ञानम् अभवत्। इदानीं सः किं करोति? ज्ञानं तु अभवत् एव, मम नाम इति सः ज्ञानरूपेण ग्रहणं कृतवान् एव। इदानीं सः तस्य चिन्तनं करोति, बोधः अर्थात् विचारं करोति। शब्दस्य अर्थं सः ज्ञातुम् इच्छति, मम नाम अर्थं किम् अस्ति। तदा सः जानाति बोध, द्वितीयस्तरः अस्ति बोधः। बोधे सः किं करोति? मम नाम अर्थात् मम परिचयः इति सः जानाति। सः तदा अवगच्छति, मम नाम अर्थात् मम परिचयः अस्ति इति सः अवगच्छति। सः विचारं करोति, सः जानाति मम नाम अर्थात् मम परिचयः अस्ति इति सः जानाति। अनन्तरम् अस्ति प्रयोगः। तृतीयस्तरः अस्ति प्रयोगः। तृतीयस्तरे प्रयोगे सः किं करोति? प्रयोगे सः कते पश्यति, मम नाम शब्दं व्यवहारं कृत्वा इदानीं सः वाक्यरचनां करोति। प्रयोगार्थात् कार्यव्यवहारं करोति। इदानीं सः मम नाम शब्दं प्रयोगं कृत्वा वाक्यं वदति, मम नाम राजेशः, मम नाम अमितः, मम नाम सुनीलः, एवं सः वाक्यानां निर्माणं करोति। तृतीयपक्षः, तृतीयसोपानं विश्लेषणं। चतुर्थसोपानम् अस्ति विश्लेषणं करोति। विश्लेषणे किं करोति? इदानीं सः पश्यति, मम नाम इति एकं शब्दं सः वदति, मम नाम सुनीलः। कदाचित् कश्चन ज्येष्ठजनः अस्ति, एक्स्पर्ट् अस्ति, सम्भाषणे एक्स्पर्ट् अस्ति। सः किं करोति? इदानीं पश्यति अत्र कुत्र अशुद्धता अस्ति। इदानीं सः पश्यति, तस्य मार्जनं करोति। सः स्वस्य मूल्याङ्कनं करोति, अनन्तरं तस्य मूल्याङ्कनम् अन्यजनैः अपि भवति। तदस्ति विश्लेषणम्, अर्थात् एनालिसिस् करोति। सः कियत् सम्यक् वदति, कियत् अशुद्धतां वदति, एतत् सर्वं सः स्वयमेव एनालिसिस् करोति। अनन्तरम् अस्ति संश्लेषणं।
संश्लेषणम् अर्थात् अन्यजनं दृष्ट्वा सः कथं वदति, अहं कथं वदामि, आवयोः मध्ये कियत् शुद्धता अस्ति, एतत् सर्वं सः मार्जनं करोति, स्वयमेव मार्जनं करोति, स्वयमेव मार्जनं करोति। एतदस्ति संश्लेषणम्। अनन्तरम् अस्ति मूल्याङ्कनम्। इदानीं सः किं करोति, मम नाम इति शब्दं प्रयुज्य नूतनं वाक्यं वदति, एतदस्ति मूल्याङ्कनम्। एवं प्रकारेण षड् पक्षाः अत्र निहिताः सन्ति: ज्ञानं, बोधः, प्रयोगः, विश्लेषणं, संश्लेषणं, मूल्याङ्कनं। चिन्तयामि भवन्तः सर्वे ज्ञातवन्तः इति, ज्ञानात्मकपक्षस्य षड् पक्षाणां विषये ज्ञातवन्तः इति चिन्तयामि। पुनः एकम् अन्यम् उदाहरणं दत्वा अपि अहं वदामि, येषां सन्देहनिवारणं न भवति ते अपि ज्ञास्यन्ति। इदानीं ज्ञानम्, अहमेकम् अत्र शब्दं वदामि, उपरि। छात्रस्य कृते वयं वदामः उपरि इति शब्दमेकम्। इदानीं सः उपरि इति शब्दं श्रुत्वा स्वस्य स्मरणे स्थापयति। प्रथमं सोपानम् अभवत्, द्वितीयसोपाने तस्य बोधनं भवति। बोधने सः किं करोति, उपरि अर्थात् उपरि भागे इति सः जानाति, द्वितीयसोपानम् अभवत्। तृतीयसोपाने सः किं करोति, उपरि शब्दं प्रयोगं कृत्वा प्रयोगं करोति, उपरि इति शब्दं सः प्रयोगं करोति, उपरि शब्दं प्रयोगं कृत्वा वाक्यनिर्माणं करोति। वृक्षस्य उपरि वानरः अस्ति इति वाक्यनिर्माणं करोति। अनन्तरं तृतीयसोपानम् अभवत्। चतुर्थसोपाने विश्लेषणं करोति। पूर्वं सः उपरि शब्दं व्यवहारं कृत्वा कथं वाक्यं वदति स्म, इदानीं कथं वाक्यं वदति, पूर्वं कथं सः उपरि शब्दं दृष्ट्वा चिन्तयति स्म, उपरि हर्षै वदति अथवा दीर्घै वदति, एतत् सर्वं स्वयमेव विश्लेषणं करोति। संश्लेषणम्, अन्यजनं पश्यति, अपरः कश्चन जनः कथम् उपरि शब्दं प्रयुज्य वाक्यं निर्माति, एषः कथं निर्माति, एतत् सर्वं स्वयमेव संश्लेषणं करोति, स्वयम् अनालिसिस् करोति। अन्ते आगच्छति मूल्याङ्कनं। मूल्याङ्कने सः नूतनवाक्यानां निर्माणं प्रयोगं च करोति। एतदासीत् ज्ञानात्मकपक्षस्य षड् पक्षाः। आशां करोमि भवन्तः सर्वे ज्ञातवन्तः। परीक्षासु अपि बहुवारम् आगच्छति। ज्ञानात्मकपक्षस्य कति वर्गाः सन्ति, कति सोपानानि सन्ति, अतः भवन्तः सर्वे एतत् स्मरणे स्थापयन्तु। ज्ञानात्मकपक्षस्य षड् पक्षाः सन्ति: ज्ञानं, बोधः, प्रयोगः, विश्लेषणं, संश्लेषणं, मूल्याङ्कनम् इति। अस्तु, इदानीं द्वितीयं सोपानं प्रति गच्छामः, अर्थात् ज्ञानात्मकपक्षात् परं भावात्मकपक्षं प्रति गच्छामः। भावात्मकपक्ष अर्थात् कदाचित् वयं कक्षां प्रति गच्छामः, छात्राणां भावनां पश्यामः। कक्षां प्रति गत्वा यदा वयं छात्राणां कृते वदामः, इदानीं वयं संस्कृतव्याकरणं पठामः, अन्यथा कदाचित् शिक्षकः गच्छति, वदति इदानीं वयं गणितं पठामः, अङ्ग्रेजी पठामः, इङ्ग्लिश् पठामः, तदा छात्राणां मनोवृत्तिः किं भवति, कथं भवति। केचन छात्राः गणितं पठितुम् अधिकम् इच्छन्ति, केचन न इच्छन्ति। केचन व्याकरणं पठितुम् इच्छन्ति, केचन वदति अरे व्याकरणं बहु कष्टमस्ति, न पठामः। एवं तेषां चिन्तनम् अस्ति। तस्य चिन्तनस्य कथं वयं परिवर्तनं कर्तुं शक्नुमः, तदेव अस्ति भावात्मकपक्षः। छात्राणां भावनासु परिवर्तनं कथम् आनयामः, कथं तेषां चिन्तने परिवर्तनं कुर्मः, तदेव अस्ति भावात्मकपक्षः। भावात्मकपक्षे अभिवृत्ति, मूल्य, रुचि, प्रशंसा इत्यादीनां परिवर्तनम् एव निरन्तररूपेण भवति। अर्थात् पूर्णरूपेण यथा भविष्यति तदर्थम् एव प्रयत्नं शिक्षकः करोति। शिक्षकः स्वशिक्षणे किं करोति, तस्य उद्देश्यं किम् अस्ति, छात्रस्य पूर्णरूपेण परिवर्तनम्, अर्थात् असम्यक् ज्ञानतः सम्यक् ज्ञानं प्रति आनयनं, तस्य एतदेव लक्ष्यम् अस्ति। अर्थात् यः छात्रः गणितम् इति शब्दं श्रुत्वा अधिकं भयं करोति, व्याकरणम् इति शब्दं श्रुत्वा यदा छात्रः अधिकं भयं करोति, तदा शिक्षकः किं करिष्यति, तदर्थम् अस्माकं किं करणीयम्, अस्मिन् विषये चिन्तनीयम्। अत्रापि षड् पक्षाः सन्ति। प्रारम्भिकसमये अस्ति ग्रहणम्, अनन्तरम् अस्ति अनुक्रिया, तृतीय अस्ति सन्तोषः, अनुमूलनं, चिन्तनं, व्यवस्था। षड् पक्षाः सन्ति। पुनः वदामि, षड् सोपानानि सन्ति, पक्षाः न, षड् सोपानानि सन्ति: ग्रहणम्, अनुक्रिया, सन्तोषः, अनुमूलनं, चिन्तनं, व्यवस्था।
एतेषां सोपानानां विषये वयम् इदानीं पश्यामः। प्रारम्भिकसमये किम् अस्ति? ग्रहणं। भावात्मकपक्षे षड् पक्षाः सन्ति, अर्थात् षड् सोपानानि सन्ति। तेषां विषये इदानीं वयं चर्चां कुर्मः। इदानीम् अस्ति प्रारम्भिकसमये प्रथमसोपानमस्ति ग्रहणम्। अत्रापि न्यूनतरतः उच्चतरस्तरं प्रति गच्छति। न्यूनतरस्तरम् अस्ति ग्रहणम्, उच्चतरस्तरम् अस्ति व्यवस्था। परीक्षासु अपि प्रश्नम् आयाति, भावात्मकपक्षस्य न्यूनतरस्तरं किम् अस्ति? तत्र भवति ग्रहणम्। अस्तु, ग्रहणम् इदानीं यदा वयं कक्षां प्रति गच्छामः तदा वयं किं कुर्मः? छात्रेभ्यः वदामः, वयम् अद्य वयं किं पठामः? व्याकरणं। किं पठामः? व्याकरणं पठामः इति वदामः। यदा वयं व्याकरणम् इति वदामः तदा छात्राणां मनसि किम् आगच्छति? अरे व्याकरणं तु बहु कष्टमस्ति। तदा ते किं कुर्वन्ति? प्रतिक्रियां दर्शयन्ति। केचन व्याकरणं पठितुम् अधिकम् इच्छन्ति, केचन चिन्तयन्ति अरे व्याकरणे तद्धित, कृदन्त, समास इत्यादि सन्ति, अतः व्याकरणं बहु कष्टमस्ति। एतत् ग्रहणं प्रथमसोपाने किमस्ति? ग्रहणं। ग्रहणं किमस्ति नाम व्याकरणम् इति शब्दं छात्राः ग्रहणं कुर्वन्ति। किमपि एव शब्दं ग्रहणं कुर्वन्तु, पठित्वा कुर्वन्तु अथवा श्रुत्वा कुर्वन्तु, किमपि ग्रहणं कुर्वन्तु। ग्रहणम् अर्थात् शब्दग्रहणं, विषयग्रहणं। विषयग्रहणात् परं किम् अस्ति? अनुक्रिया। अनुक्रिया अर्थात् प्रतिक्रिया। तेषां प्रतिक्रिया का अस्ति? यदि उत्तमा प्रतिक्रिया अस्ति समस्या नास्ति। यदि छात्राः संस्कृतं पठितुम् इच्छन्ति तत्र समस्या नास्ति। किन्तु यदि छात्राः तत्र संस्कृतं पठितुं न इच्छन्ति तदा अस्माकं किं करणीयं? तदेव अस्ति सन्तोषः। द्वितीय सोपानमस्ति अनुक्रिया। अग्रे अस्ति तृतीयं सोपानं सन्तोषः। इदानीं शिक्षकः पश्यति, यदि छात्राणाम् अनुक्रिया उत्तमा अस्ति समस्या नास्ति, यदि अनुत्तमा अस्ति तदा शिक्षकः किं करोति? वदति नहि, अद्य वयं सङ्गणकेन PPT द्वारा किञ्चित् वयं गीतमाध्यमेन, नृत्यमाध्यमेन व्याकरणं पठामः। तदा छात्राः उत्तमम् अस्ति इति चिन्तयन्ति। अन्यथा शिक्षकः व्याकरणस्य महत्त्वं बोधयति, अनेन छात्राः किं कुर्वन्ति? सन्तोषाः भवन्ति, उत्तमम् इति चिन्तयन्ति। अनन्तरं किम् अस्ति? अनन्तरमस्ति अनुमूलनम्। अनुमूलने छात्रः परिस्थितिपरिवर्तनेन सति स्वव्यवहारे स्थिरभावस्य प्रदर्शनं करोति। अत्र चतुर्थे सोपाने छात्रः किं करोति? विषयं ज्ञातवान्, इदानीं व्याकरणस्य महत्त्वं सः ज्ञातवान्, इदानीं व्याकरणेन कः लाभः इदानीं सः ज्ञातवान्। इदानीं छात्रः किं करोति? स्थिरभावं तत्र दर्शयति। इदानीं सः भयं न करोति, अत्र किं करोति? सः स्थिरभावं दर्शयति। अग्रे किम् अस्ति? पञ्चमं सोपानम् अस्ति चिन्तनम्। अत्र शिक्षकः मूल्यस्य महत्त्वं दर्शयन् छात्रेभ्यः उचितनिदर्शनं करोति। चिन्तनम्, इदानीं छात्रस्य चिन्तनं किं करोति शिक्षकः? इदानीं छात्रेभ्यः उचितमार्गं प्रति नयति, उचितरूपेण पाठयति, सम्यक् रूपेण पाठयति, तस्य महत्त्वं बोधयित्वा पाठयति। एतदस्ति चिन्तनं, पञ्चमं सोपानम्। अन्ते अस्ति व्यवस्था। अनन्तरं शिक्षकः किं करोति? छात्रः किं करोति? यान् अङ्कान् प्राप्तवान् तस्य सदुपयोगः कथं करोति तदेव सः पश्यति। एवं क्रमेण भावात्मकपक्षस्य अपि षड् सोपानानि सन्ति। परीक्षासु अपि बहुवारम् आयाति भावात्मकपक्षस्य कति सोपानानि सन्ति, पुनश्च न्यूनतरं स्तरं किम् अस्ति, उच्चतरसोपानं किम् अस्ति, एतदपि कदाचित् परीक्षासु आयाति। अन्ते आगच्छति शिक्षणस्य अन्तिमम् उद्देश्यम् अस्ति किमस्ति? मनोगत्यात्मकपक्षः, अर्थात् मानसिकस्थितिषु, अर्थात् छात्रस्य मनोवृत्तीनाम् अपि परिवर्तनं। मनोगत्यात्मकपक्षः गामकक्रियासु शारीरिकक्रियासु च अधिकबलं ददाति। अत्र किं करोति? मनोगत्यात्मकपक्षः शारीरिकक्रियासु अपि अधिकबलं किं करोति? प्रदानं करोति। अस्मिन् क्षेत्रे बेञ्जमिन् ब्लू महोदय अपि उक्तवान्, अत्र षड् पक्षाः इति। प्रारम्भिकसमये अस्ति उद्दीपनं, द्वितीयं कार्यकरणं, तृतीयं नियन्त्रणं, चतुर्थं समायोजनं, स्वाभाविकीकरणं, स्वभावः। एते षड् पक्षाः सन्ति।
परीक्षासु अपि प्रश्नम् आगन्तुं शक्नोति। बेञ्जमिन् ब्लूम् महोदयानुसारं मनोगत्यात्मकस्य कति पक्षाः इति। किन्तु मनोगत्यात्मकपक्षे बेञ्जमिन् ब्लूम् महोदयस्य मतं बहुजनाः न स्वीकुर्वन्ति। तत्र अपरः कश्चन वैज्ञानिकः स्पिन्सन् क्लिबर्श्च एतस्य पञ्चभागः स्वीकृतः। अनन्तरम् अन्य कश्चन वैज्ञानिकः द्वयं स्पिन्सन् क्लिबर् वैज्ञानिकद्वयं तस्य मतं प्रायतः जनाः स्वीकुर्वन्ति। तेषां मतम् अस्ति प्रत्यक्षीकरणं, व्यवस्था, निर्देशात्मक अनुक्रिया, कार्यप्रणाली, जटिलप्रत्यक्ष अनुक्रिया। एते 6 सोपानानि सन्ति। एतेषां सोपानानाम् एव प्रायतः बहुषु स्थानेषु प्रयोगं भवति, बहुषु परीक्षासु अपि आगच्छति। इदानीं वयं पश्यामः मनोगत्यात्मकपञ्चपक्षाः ये सन्ति तेषाम् उदाहरणं, तेषां सोपानानां नामानि। प्रारम्भिकसमये अस्ति उद्दीपनम्। एतदस्ति उद्दीपनं बेञ्जमिन् ब्लूम् महोदयस्य उद्दीपनं, कार्यकरणं, पुनः अस्ति नियन्त्रणं, समयोजनं, स्वाभाविकरणम्। एतत् बेञ्जमिन् ब्लूम् महोदयस्य एते 6 सोपानानि सन्ति। इदानीं वयं पश्यामः स्पिन्सन् पुनश्च क्लिबर्श्च एतयोः महोदययोः यद् सोपानानि सन्ति, यत् 5 सोपानानि सन्ति, तेषां वयम् इदानीम् अध्ययनं कुर्मः। प्रारम्भिकसमये अस्ति प्रत्यक्षीकरणं। प्रत्यक्षीकरणम् अर्थात् ज्ञान इन्द्रिय बाह्यवस्तूनां सम्बन्धे रुचिः, प्रेरणा च आधारेण सजगतया प्रक्रिया एव प्रत्यक्षीकरणम् अस्ति। अर्थात् किमपि बाह्यवस्तु अस्ति, ज्ञान इन्द्रियद्वारा यदा वयं तत् प्रत्यक्षरूपेण ज्ञानग्रहणं कुर्मः, यथा वयं कदाचित् किं कुर्मः, नारिकेलफलम् इति प्रारम्भिकसमये शृणुमः, नारिकेलफलम् इति। यदा वयं नारिकेलं पश्यामः, प्रत्यक्षरूपेण पश्यामः, तदा जानीमः एतद् नारिकेलफलम् इति। लघुबालानां कृते पिता माता वदन्ति, धेनुचित्रं प्रदर्श्य वदन्ति, एतद् धेनु धेनु धेनु। अनन्तरं यदा सः लघुबालः धेनुं पश्यति, तदा सः जानाति, अरे एतद् धेनुः अस्ति इति। अनन्तरं द्वितीयसोपानम् अस्ति व्यवस्था। प्रत्यक्षीकरणम् अर्थात् ज्ञान इन्द्रियद्वारा साक्षात् प्रत्यक्षवस्तुम् एव दर्शनम् एव प्रत्यक्षीकरणम्। एतदस्ति प्रत्यक्षीकरणं। द्वितीयं सोपानम् अस्ति व्यवस्था। व्यवस्था प्रारम्भिकसमायोजनारूपा वर्तते, या विशिष्टप्रकारस्य क्रियाभ्यः अनुभवैश्च क्रियते। शिक्षितविषयवस्तु एकस्मिन् सूत्रे गुम्फमानप्रक्रियाम् अस्य प्रयोगः क्रियते। अर्थात् प्रारम्भिकसमये प्रारम्भिकयोजना एव अस्ति, अस्माकं किं करणीयं किं न करणीयम् इत्यादि चिन्तनम् अस्ति व्यवस्था। अग्रे अस्ति निर्देशात्मक अनुक्रिया। निर्देश अनुसारं यत् क्रियां वयं कुर्मः तदस्ति निर्देशानुक्रिया। कार्यप्रणाली, चतुर्थं सोपानमस्ति कार्यप्रणाली। छात्रेषु उचितप्रतिक्रियायाः आत्मविश्वासः उत्पाद्यते। एतदर्थं संस्कृतशिक्षणे मध्ये मध्ये प्रश्नाः पृच्छ्यन्ते, कक्षाकार्यं गृहकार्यं च प्रदाद्यते। अत्र किमस्ति, कार्यप्रणाल्यां गृहकार्यं भवति, पुनश्च कक्षाकार्यमस्ति। एतद्वारा छात्राणाम् अपि विकासः भवति। जटिलप्रत्यक्षानुक्रिया। मनोगत्यात्मकपक्षस्य सर्वश्रेष्ठतमस्तरः जटिलप्रत्यक्ष अनुक्रिया कथ्यते। स्तरेऽस्मिन् छात्रेषु जटिलतमकार्यम् अल्पशक्ति अल्पसमयस्य सम्पन्नकरणं च योग्यतायाः विकासः क्रियते। अर्थात् पञ्चम सर्वोत्तमक्रिया अस्ति जटिल प्रत्यक्ष अनुक्रिया। अत्र छात्राणां कृते न्यूनं कालं भवति, कालेऽस्मिन् छात्राः स्वस्य दक्षताम् अत्र प्रदर्शयन्ति। एतदस्ति अन्तिमं सोपानं जटिलप्रत्यक्ष अनुक्रिया इति। एतदासीत् मनोगत्यात्मकपक्षस्य 5 सोपानानि। प्रायतः परीक्षासु आगच्छति मनोगत्यात्मकपक्षस्य सर्वोत्तमक्रिया का, सर्वन्यूनतमक्रिया का वा सर्वन्यूनतमसोपानं किम्। अद्य वयं यत्किमपि पठितवन्तः, एतेषु विषयेषु वयं श्वः अभ्यासमपि कुर्मः। प्रश्नमाध्यमेन कीदृशाः प्रश्नाः आगच्छन्ति
तस्मिन् विषये अपि वयं श्वः आलोचनां कुर्मः। यदि किमपि सन्देहः इत्यादिकं भवति तर्हि भवन्तः टेलिग्राम् माध्यमेन प्रष्टुम् अर्हन्ति। नमस्कारः। वयं पुनः अग्रिमदिवसे मिलामः। तत्र वयं संस्कृतशिक्षणस्य उद्देश्यसम्बन्धीयप्रश्नानाम् आलोचनां कुर्मः। पुनः माध्यमिकस्तरे संस्कृतशिक्षणस्य किं महत्त्वम् उद्देश्यम् अस्ति तस्मिन् विषये आलोचनां कुर्मः। तावत्पर्यन्तम् अहं तिष्ठामि। नमस्कारः। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्।